हरे ओम भूर्भुवः स्वः नमसे रुद्रमन्यवतोदैकवे नमः बाहुव्यां तते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिघों गिरिसन्तहस्ते विवर्गस्तवे शिवां गिरित्रताङ्गुरुमाहिकुं श्रीपुरुषं जगतो शिवेन वचसा त्वा गिरिसाक्षापदामसि यथा नः सर्वमिज्जगदैक्ष्मकुं सोमना असतो अद्य भोक्षदधिपक्तात्रनमो दैव्यो बृहगो अहिश्च सर्वाञ्जं वयं सर्वाश्च जातु धान्यो धराचीः पराशुभो असौ यसाम्भ्रौ अरुण उत बभ्रुः सुमङ्गलः जे चैनकुं रुद्रा अभितो दिक्षुषिताः सहस्रशो वैखा तुम्हेड ईमहे असौ जो बर्वति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुके अधोजे अशस्त्वानोह तेभ्यो करं नमः प्रमुञ्च धन्वनस्तमुभयोरात्म्योर्जाम्यो जास्यते हस्तैकवः पराता भगवोपविजन्दनुः कपन्दिनो विशल्यो बाणवान् उदो अनेशन्न सजा इकव आगुरसलिगङ्गदिः जाते हे जरमीन्दस्तमासे बभूव ते धनुः दयास्मन् विश्वतस्त्वमयक्ष्मया परिभुज परिदे धन्मनो हे कृष्णां मृणक्तु विश्वतः अधोजय गुदिस्तवारे अस्मन्निदेहितं मो अवतत धनुषगुं सहस्राक्षशदे कुदे निशीटशल्यानां मुखाशुभो नः सुमना भव नमस् आयुधाय नादताय दुष्वमेवाभ्यामुदते नमो बाह्व्यां तव धन्वने मानो महान्तमुत मानो सर्वगं मान उक्षन्तमुतमान उक्षितं मो मानोपदीः पितरं भूतमातरं मानः प्रियास्तन्वो रुद्रनीलिकः मानस्तो वेदनये मान आयुखि मानो गोखुमानो अश्वे गुरीरिकः मानो वीरान्द्रभामिनोपदीर्हविमन्तः सतमित्वा हवामहे नमो हिरण्यबाहवेशे बाहवेशे नान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्मिञ्जराय द्वितीमते पथीनां पतये नमो नमो हरिकेशायोपवीतने पृष्ठानां पतये नमो नमो बभ्रुषाय व्याधिनीनां पतये नमो नमो भवसहित्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय गदीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय व्याधिनीनां पतये नमो नमो निखङ्गिणे खगुवास्तेनानां पतये नमो नमो निचेरवे परिचराय अरण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणै बुधिमते दुष्कराणां पतये नमो नमः सृगायिभ्यो जिघागुंसदुं सततां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चर्द्यो विक्रन्दानां पतये नमः नमः श्रीगणे गिरिचराय कुलुञ्चानां पतये नमो नमः युग्मद्भ्यो धन्नवाय वृषभो नमो नमः आतन्नवानेभ्यः प्रतिददाने वृषभो नमो नमः आयसभ्यो सदृशभो नमो नमो विसृजिद्भ्यो विद्युद्वृषभो नमो नमः स्वपद्भ्यो जाग्रद्वृषभो नमो नमः शयानेभ्य आसीने वृषभो नमो नामस्तिष्ठद्भ्यो धावद्वृषभो नमो नमः सभाभ्यः सभापति वृषभो नमो नमो श्वेभ्यो श्वपति वृषभो नमो नमः आव्यादिनीभ्यो विभ्यन्ति वृषभो नमो नमः उग्रमृणाविस्त्रगुम् अधिवृषभो नमो नमो गणेभ्यो गणपति वृषभो नमो नमो भ्रातेभ्यो भ्रातपति वृषभो नमो नमो वृक्षेभ्यो वृषपति वृषभो नमो नमो विरूपेभ्यो विश्वरूपे वृषभो नमो नमः सेनाभ्यः सेनानि वृषभो नमो नमो रथेभ्यो रथे वृषभो नमो नमः क्षत्रिभ्यः सङ्गृहीत वृषभो नमो नमो महाभ्यो अर्भयो वृषभो नमः नमस्तक्षभ्यो रथकारे वृषभो नमो नमः कुलालेभ्यः कर्मारे वृषभो नमो नमो निखादेभ्यः पुण्यष्टे वृषभो नमो नमः स्वनिभ्यो मृगये वृषभो नमो नमः शुभः शुभति वृषभो नमो नमो
भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शतिकण्ठाय च नमः कपर्दने च वित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च स्विविष्टाय च नमो वीरुष्टमाय च कुमते च नमो रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वरदाय सप्रते च नमो गिराय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय चावसुन्याय च नमो नादेयाय द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो अर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुकेणाय चाचुरताय च नमः शूराय चाववेदिने च नमो बिल्मिने च कवचने च नमो बर्मिणे च परूथिने च नमः श्रुताय च कृतसेनाय च नमो दुन्दव्याय च हरण्याय च नमो दशवे च ब्रह्मशाय च नमो निघङ्गणे च बुद्धिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च तन्मने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विग्रहाय च कूप्याय च वट्याय च नमो विग्रहाय चातप्याय च नमो मेघ्याय च विद्युद्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च दिग्म्याय च नमो वास्तव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्त्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किगुंशिलाय च शयणाय च नमः कपर्दने च पुलसये च नमः हिरण्याय च प्रपत्याय च नमो वृद्याय च गोष्ठ्याय च नमस्तल्प्याय च गीज्याय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गब्बरिष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च रस्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः गुरुमाणाय च विघ्नदे च नमः आकितदे च प्रकितदे च नमः इहुकजो धनकदृषभो नमो नमो गिरिकेभ्यो देवानागुमृतेभ्यो नमो विचिन्नत्येभ्यो नमो विक्षिणत्येभ्यो नमः आनिदहदेभ्यः द्रापे अंधसुत्वे दरिद्रनीललोहित आसाम्प्रजानामेघाम्बसूनां नाभेर्मारोगमोचनः किञ्चना ममत इमा रुद्राय तपसे कपर्द्रीशैर्वीराय प्रवरामहे मतीः जता समसुपदे चतुर्पदे विषम शम गामेऽस्मिन्नातुरं मौजाते रुद्रशिवा तनुः शिवा विश्वाः वेगजी शिवा रुद्रस वेगजी तनो मृडजीवसे परिणोद्रसे त्रिवणत्रिपदे खसुर्मदीर्घायोः अवस्थिरामाघावद्विसनुगमीजस्तुगाय तनयाय रविरुष्टवशपतपशूनः सोमना भव परमे वृक्षाय तुम निदाय कृतिं आचर पिनाकं विवृदागये विकृतरविलोहित नमस्ते अस्तु भगवाः जास्ते सहस्रगुं हेतयुन्यमस्मिन्निबन्धुताः सहस्राणि च हस्ततो बाहुस्तव हेतयः तासामीशानो भगवः पराचीनामुखागदि असङ्ख्यातः सहस्राणि जीर्रुद्रा अधिभूम्यां मौतेघां तत्रयोजनेव धन्मानि तन्मसि अस्मिन् मतिरडवेन्तरिक्षे भवादिदेघां तत्रयोजनेव धन्मानि तन्मसि नीलग्रीवाः सतिकण्ठा देवं रुद्रा उपसृताः दीघां तत्रयोजनेव धन्मानि तन्मसि नीलग्रीवाः शतिकण्ठाः सर्वा अधः क्षमाकराः दीघां तत्रयोजनेव धन्मानि तन्मसि ये वृक्षयुगजपिञ्जरा नीलग्रीवा विलोहिताः दीघां तत्रयोजनेव धन्मानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दनः दीघां तत्रयोजनेव धन्मानि तन्मसि ये प्रदां प्रतिरक्षैर्वृदायुर्दः दीघां तत्रयोजनेव धन्मानि तन्मसि ये तीर्थानि विचरन्ति स्रगास्तानि गङ्गिणः तेघां तत्रयोजनेव धन्मानि तन्मसि येन्नेगुविविदन्ति पात्र्यगुविवितो जनन्नो तेघां तत्रयोजनेव धन्मानि तन्मसि जयेतावन्तश भूयागुं शतदिसु रुद्रामश्री तेघां तत्रयोजनेव धन्मानि तनुषि नमो रुद्रेभ्यो जय देवी जय खाम्बारे गमिकवः
तेभ्यो दश प्राचीर दश दक्षिणात् दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो असुतेनो वन्दुतेनो मृडयन्तु तेजं दिक्मो यचनो द्वेष्टतमेघां जम्बे दद्मः नमो सुद्रेभ्यो जिन्तरिक्षे जेघां वातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो असुतेनो वन्दुतेनो मृडयन्तु तेजं दिक्मो रचनो द्वेष्टतमेघां जम्मे दद्मः नमो रुद्रेभ्यो जे पृथिव्यां जे घामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो असुतेनो वन्दुतेनो मृडयन्तु तेजं दिक्मो रचनो द्वेष्टतमेघां जम्मे दद्मः हरिः ओम् मा